अभिवादये अहमस्मि गवीश द्विवेदी यत्र भवतां स्वागतम् एतस्मिन् डीडी न्यूज़ वार्ता प्रसारणे। आदौ प्रमुखवार्ताः। प्रधानमंत्री नरेंद्र मोदी अद्य कुर्यात् आन्ध्रप्रदेशस्य प्रवासम्। आन्ध्रप्रदेशार्थं सार्धत्रयोदशसहस्रकोटिरूप्यकाणां विकासपरियोजनाः उपायनीकुर्यात्। असौ श्री भ्रमराम्बा मल्लिकार्जुनस्वामिदेवस्थानम् इत्यत्र कुर्यात् पूजानुष्ठानम्। बिहारराज्ये द्वयोः अपि संयुत्योः योजनादिकं प्रवर्तमानं। दिल्ल्याम् अमितशाहं सम्मिल्य उपेन्द्र कुशवाहा इत्यसौ उक्तवान् राष्ट्रियजनतान्त्रिकसंयुत्यां सर्वं सम्यक् अस्ति। प्रथमचरणीय नामाङ्कनार्थं तावत् एकमेव दिनमवशिष्टं, परं महासंयुत्याम् एतावता पूर्णतां न गतः आसनावण्टनक्रमः। रक्षामंत्री राजनाथ सिंहः ब्राजील देशेन उपराष्ट्रपतिना गेराल्डो अल्कमिन इत्यनेन उपवेशनं विहितवान्। देशाभ्यां सैन्यरक्षोद्योगादिसहयोगसहितं परस्परं हितक्षेत्रेषु विचाराः तत्र विनिमयीकृताः। दिल्ल्याः अथ राष्ट्रियराजधानीक्षेत्रस्य वासिभ्यः दीपावल्याः पूर्वं शीर्षन्यायालयपक्षतः सुखावहः निर्णयः। न्यायालयेन तावत् आग्नेयक्रीडनकप्रयोगसम्बद्धः पूर्णावरोधपरः प्राक्तनः निर्णयः परिवर्तितः। आग्नेयक्रीडनकप्रयोगः साम्प्रतं ससमयः शीर्षन्यायालयेन अभिस्वीकृतः। अक्टोबर् मासस्य 18 दिनाङ्कात् 20 दिनाङ्कं यावत् भवेत् आग्नेयक्रीडकाणां विक्रयणं। 19-20 च दिनाङ्कयोः भविष्यति तत्प्रयोगानुमतिः। कॉमनवेल्थ गेम्स 2030 इत्येतस्य आध्यक्ष्यं भारतं निर्वहेत्। राष्ट्रमण्डलसङ्घस्य कार्यकारिमण्डलेन आयोजनार्थं समुपस्थापितः अहमदाबादनगरस्य नाम प्रस्तावः। नवम्बर् मासस्य 26 दिनाङ्के भविष्यति अन्तिमनिर्णयः। सम्प्रति वार्ताः विस्तरेण। प्रधानमन्त्री नरेंद्र मोदी अद्य आन्ध्रप्रदेशप्रवासक्रमे सार्धत्रयोदशसहस्रकोटिरूप्यकमूल्यसमन्वितानां विकासपरियोजनानां शिलान्यासादिकं कुर्यात्। प्रधानमन्त्री आन्ध्रप्रदेशस्य कुर्नूलक्षेत्रे यासां परियोजनानां समारम्भं कुर्यात् तासु औद्योगिकविकासोर्जा मार्ग रेलमार्ग विस्तारसम्बद्धानि क्षेत्राणि इतोपि द्रुतगतिम् अवाप्नुयुः। प्रधानमन्त्रिणः आन्ध्रप्रदेशगतम् अद्यतनं प्रवासमालक्ष्य जनेषु भृशम् उत्साहः प्रोच्यमानः अस्ति। प्रधानमन्त्री नरेंद्र मोदी तावदद्य आन्ध्रप्रदेशस्य यात्राक्रमे स्वके श्रीशैलं स्थले श्री भ्रमराम्बा मल्लिकार्जुनस्वामिदेवस्थानं सम्प्राप्य पूजनादिकम् अनुष्ठीयात्। एतत् स्थानं 12 ज्योतिर्लिङ्गेषु अन्यतममस्ति। तत्रैव शक्तिपीठम् अपि विद्यते। आन्ध्रप्रदेशस्य कुर्नूलमण्डलस्थे श्रीशैलपर्वते तीर्थस्थलमेतत् विद्यते। तत्रैव प्रधानमन्त्री मोदी षोडशोपचारपुरस्सरं पूजानुष्ठानं कुर्यात्। बिहारराज्ये विधानसभानिर्वाचनक्रमे द्वयोः अपि संयुत्योः संयोजनवियोजनादिकं प्रवर्तमानमस्ति। तावत् उपेन्द्र कुशवाहा इत्यसौ दिल्ल्याम् अमितशाहं सम्मिलितवान्। असौ च उक्तवान् यत् राष्ट्रियजनतान्त्रिकसंयुत्यां सर्वं सम्यक् अस्ति। अस्माकं संयुत्याः एव जयः भविष्यति। अवधातव्यमस्ति यत् प्रथमचरणीयनामाङ्कनार्थम् एकम् एव दिनम् अवशिष्टमस्ति, परम् इण्डी इति महासंयुत्याम् आसनावण्टनक्रमः एतावता पूर्णतां न गतः। एतन्मध्ये भाजपा इत्येतेन दलेन एकाधिकैकशतासनसम्बद्धानां स्वप्रत्याशिनां नामानि समुद्घुष्टानि सन्ति। रक्षामंत्री राजनाथ सिंहः ह्यः नवदिल्ल्यां ब्राजील देशस्य उपराष्ट्रपतिं गेराल्डो अल्कमिन इत्येतं सम्मिलितवान्। एतस्मिन् क्रमे ब्राजील देशस्य रक्षामंत्री जोस मुसियो मोइन्टेरियो फिल्हो इत्यसौ अपि उपस्थितः आसीत्। तावत् भारत ब्राजील देशयोः मध्ये रक्षौद्योगिकक्षेत्रगतसहयोगं समेत्य अनेक पारस्परिकहितसम्बद्धक्षेत्राणि आधृत्य विचाराणाम् आदानप्रदानादिकं जातम्। रक्षामंत्री राजनाथ सिंहः देशद्वयस्य मध्ये सुस्थिरान् दीर्घकालिकसम्बन्धान् विशिष्य प्रतिपादितवान्।
दिल्ल्याः अथ राष्ट्रियराजधानीक्षेत्रस्य वासिभ्यः दीपावल्याः पूर्वं शीर्षन्यायालयपक्षतः सुखावहः निर्णयः। न्यायालयेन तावत् आग्नेयक्रीडनकप्रयोगसम्बद्धः पूर्णावरोधपरः प्राक्तनः निर्णयः परिवर्तितः अस्ति। आग्नेयक्रीडनकप्रयोगः साम्प्रतं ससमयः शीर्षन्यायालयेन अभिस्वीकृतः अस्ति। एतदनुसारम् अक्टोबर मासस्य 18 दिनाङ्कात् 20 दिनाङ्कं यावत् आग्नेयक्रीडकानां विक्रयणं भविष्यति। 19-20 च दिनाङ्कयोः तत्प्रयोगानुमतिः भविष्यति। केन्द्रीय गृह सहकारिता मंत्री अमित शाहः अद्य नवदिल्ल्यां पलायितानाम् अपराधसम्बद्धाततायिनां प्रत्यर्पणम् आह्वानानि रणनीतयः च इत्याख्यस्य सम्मेलनस्य उद्घाटनं कुर्यात्। दिवसद्वयीयस्य सम्मेलनस्य आयोजनं केन्द्रीयान्वेषणाभिकरणं करोति। अत्र सम्मेलने राज्यारक्ष्यभिकरणानाम् अनेक वरिष्ठाधिकारिणः सम्मिलिताः भवेयुः। डीएमके इत्येतस्य दलस्य हिन्दीभाषा विरोधपरं मुखं पुनरपि समक्षमायातमस्ति। वस्तुतः तमिलनाडुराज्यप्रशासनेन हिन्दीभाषाम् आलक्ष्य प्रतिबन्धं विधातुं विधेयकं प्रस्तुतुं सिद्धमस्ति। मुख्यमंत्री एम.के. स्टालिन् इत्यसौ विधानसभासत्रस्य अन्तिमे दिने विधेयकमेतत् प्रस्तोतुम् अर्हति। एतदन्तर्गतं तमिलनाडुराज्ये हिन्दीभाषासमाश्रितानि प्रचारपराणि पट्टिकादीनि अथ हिन्दीचलच्चित्रप्रदर्शनानि च अवरुद्धानि भविष्यन्ति। तावत् स्थानीयहिन्दीभाषी समुदाये एतद् आलक्ष्य दुःखस्य असन्तोषस्य च वातावरणं दृश्यमानमस्ति। दिल्ली विश्वविद्यालयस्य मिरांडा हाउस इत्याख्यस्य महाविद्यालयस्य संस्कृताध्ययनकेन्द्रस्य अथ केन्द्रीय संस्कृतविश्वविद्यालयस्य संयुक्ततत्त्वावधाने विकसितभारतस्य सन्दर्भे संस्कृतग्रन्थानां भूमिका इत्येतस्मिन् विषये एकदिवसीयः राष्ट्रियसंस्कृतोन्मुखीकरणकार्यक्रमः आयोजितं गतः। तावत् अस्य कार्यक्रमस्य प्रयोजनमासीत् संस्कृतभाषायाः अथ भारतीयपरम्परायाः प्राचीनग्रन्थानाम् आधुनिकभारते प्रासङ्गिकता योगदानं च। अनुक्रमं तावत् कार्यक्रमः अयं दीपप्रज्वालनेन अथ मन्त्रोच्चारैः समं समारब्धः। तावत् 5 सत्रेषु विभक्ते एतस्मिन् कार्यक्रमे विद्वज्जनाः स्वं स्वं वक्तव्यमपि कथितवन्तः। एतस्मिन् हि अवसरे भारतप्रशासनस्य सचिवः डॉक्टर राजीवमणिवर्यः विकसितभारतस्य लक्ष्यप्राप्तये मनीषिभिः कृतानि योगदानानि अभिलक्ष्य स्वमन्तव्यं प्रकाशितवान्। हमारे प्राचीन ऋषि मुनियों ने अनवरत कई सदियों तक तपस्या करके इतना ज्ञान अर्जित किया और हर विधा में अर्जित किया, चाहे वो मेडिसिन हो, एस्ट्रोलॉजी हो, एस्ट्रोनॉमी हो, केमिस्ट्री हो, मेटलर्जी हो, इंजीनियरिंग हो, आर्किटेक्चर हो और लॉ हो। लॉ के जो इतने प्रिंसिपल्स, जो ऑर्डरली सोसाइटी को जो डेवलप हुआ है और जिसकी वजह से भारत को आज हम एक सांस्कृतिक एक रूपता में देख पाते हैं, वो सारा इन मनीषियों का योगदान है। इन मनीषियों के योगदान जो हज़ारों साल तक भारत की सांस्कृतिक एकता को उसने जिंदा रखा, उसका पोषण किया, जितना ज्ञान उनके ग्रंथों में उन्होंने रचनाएं की उसमें है, उससे हम अगर थोड़ा बहुत भी ज्ञान प्राप्त कर सकें, 2047 का जो विकसित भारत का ध्येय है वो बहुत आसानी और सुगमता से प्राप्त कर सकते हैं। मिरांडा हाउस महाविद्यालयस्य प्राचार्या कार्यक्रमं श्लाघितवती। असौ उक्तवती एतादृशः कार्यक्रमः विकसितभारताय निश्चप्रचं लाभदायकः अस्ति। लॉ में, गवर्नेंस में, इसके अंदर भी अगर हम एंशिएंट टेक्स्ट को देखें या हेल्थ ग्राउंड्स पे देखें या किसी भी तरह से सस्टेनेबिलिटी पे देखें तो हमें काफ़ी कुछ अपने ट्रेटाइसेस से मिलेंगे और उसको हमें जोड़ना चाहिए। तो ये लर्निंग सेंटर संस्कृत को सीखना और एक ब्रिज बिटवीन ट्रेडिशन एंड मॉडर्निटी उसके बारे में भी बना रहा है और संस्कृत टेक्स्ट के थ्रू बनाना, ये हमारा मेजर फोकस रह रहा है। संस्कृत विद्वत्सु तावत् प्रोफेसर रंजन कुमार त्रिपाठी अथ पंकजा घई इत्येषा विकसितभारतस्य संकल्पनायै संस्कृतस्य अध्ययनम् अत्यावश्यकम् इति प्रतिपादितवन्तौ। 2047 इति तमे वर्षे यदि विकसितं भारतं कथं स्यादिति चिन्तयामः वयं, तर्हि यावन्तोपि तत्र विद्यार्थिनः वर्तन्ते, यावन्तोपि शिक्षकाः वर्तन्ते,
तेषां मनसि किमपि विशिष्टं चिन्तनं स्यात्। ते चिन्तयेयुः यद् मदीयः धर्मः कः, अहम् एतत् कार्यं करिष्यामि। योजनाबद्धं यदि कार्यं मनसि आगच्छेत् तर्हि नूनमेव अयं सङ्कल्पः चरितार्थो भविष्यति इति अहं मन्ये। इदानीं भारतदेशं विकासस्य मार्गे प्रशस्तः अग्रे चलति। तत्र संस्कृतशास्त्राणाम् अध्ययनं कृत्वा वस्तुतः विकासः भवेत् तर्हि उत्तमः इति अस्माकं सङ्कल्पना, अस्माकम् इच्छा वर्तते। भारतीय क्रीडा प्रेमिभ्यः सुखावहा वार्ता। भारते 20 वर्षेभ्यः परं कॉमनवेल्थ गेम्स इत्यस्य नाम राष्ट्रमण्डलक्रीडा समायोजनस्य अनुष्ठानं जायेत। कॉमनवेल्थ गेम्स 2030 इत्येतस्य अध्यक्षं भारतं निर्वहेत्। राष्ट्रमण्डलसङ्घस्य कार्यकारिमण्डलेन आयोजनार्थम् अहमदाबादनगरस्य नाम प्रस्तावः तावत् उपस्थापितः अस्ति। नवेम्बर् मासस्य 26 दिनाङ्के च एतत् सम्बद्धः अन्तिमः निर्णयः प्रकाशयिष्यते। एतत् हि वार्तासंस्करणम् अधुना सम्पद्यते। अभिनवाभिः वार्ताभिः सह पुनः उपस्थास्यामः। तावन् मङ्गलं भूयात्।